अथ श्री हनुमान अष्टोत्तरशतनाम स्तोत्रम्। हनुमान् अंजनापुत्रो वायुसूनुर्महाबलः रामदूतो हरिश्रेष्ठः सूरीकेसरिनन्दनः। सूर्यश्रेष्ठो महाकायो वज्री वज्रप्रहारवान् महासत्वो महारूपो ब्रह्मण्यो ब्राह्मणप्रियः। मुख्यप्राणो महाभीमः पूर्णप्रज्ञो महागुरुः ब्रह्मचारी वृक्षधरः पुण्यः श्रीरामकिङ्करः। सीताशोकविनाशी च सिंहिका प्राणनाशकः मैनाकगर्वभङ्गश्च छायाग्रहनिवारकः लङ्कामोक्षप्रदो देवः सीतामार्गणतत्परः रामाङ्गुलीप्रदाता च सीताहर्षविवर्धनः महारूपधरो दिव्यो ह्यशोकवननाशकः मन्त्रीपुत्रहरो वीरः पञ्चसेनाग्रमर्दनः दशकण्ठसुतघ्नश्च ब्रह्मास्त्रवशगोव्ययः दशास्य सल्लापपरो लङ्कापुरविदाहकः तीर्णाब्धेः कपिराजश्च कपियूथप्ररञ्जकः चूडामणिप्रदाता च श्रीवश्यः प्रियदर्शकः कौपीनकुण्डलधरः कनकाङ्गदभूषणः सर्वशास्त्रसुसम्पन्नः सर्वज्ञो ज्ञानदोत्तमः मुख्यप्राणो महावेगः शब्दशास्त्रविशारदः बुद्धिमान् सर्वलोकेशः सुरेशो लोकरञ्जकः लोकनाथो महादर्पः सर्वभूतभयापहः रामवाहनरूपश्च सञ्जीवाचलभेदकः कपीनां प्राणदाता च लक्ष्मणप्राणरक्षकः रामपादसमीपस्थो लोहितास्यो महाहनुः रामसन्देशकर्ता च भरतानन्दवर्धनः रामाभिषेकलोलश्च रामकार्यधुरन्धरः कुन्तीगर्भसमुत्पन्नो भीमो भीमपराक्रमः लाक्षागृहाद्विनिर्मुक्तो डिडिम्बासुरमर्दनः धर्मानुजः पाण्डुपुत्रो धनञ्जयसहायवान् बलासुरवधोद्युक्तः तद्ग्रामपरिरक्षकः भिक्षाहाररतो नित्यं कुलालगृहमध्यगः पाञ्चाल्युद्वाहसञ्जातसम्मोदो बहुकान्तिमान् विराटनगरे गूढचरः कीचकमर्दनः दुर्योधननिहन्ता च जरासन्धविमर्दनः सौगन्धिकापहर्ता च द्रौपदी प्राणवल्लभ पूर्णबोधो व्यासशिष्यो यतिरूपो महामतिः दुर्वादी गजसिंहस्य तर्कशास्त्रस्य खण्डनः बौद्धागमविभेक्ता च साङ्ख्यशास्त्रस्य दूषकः द्वैतशास्त्रप्रणेता च वेदव्यासमतानुगः पूर्णानन्दः पूर्णसत्त्वः पूर्णवैराग्यसागरः अष्टोत्तरशतं दिव्यं वायुसूनोर्महात्मनः यः पठेत् श्रद्धया नित्यं सर्वबन्धात् प्रमुच्यते इति श्रीपद्मोत्तरखण्डे श्रीहनुमान् अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।